ओम नम शिवाय हर हर महादेव शंभो कार्तिक का शुभाकांक्षल अंदर की ब्रह्म मुरारीचितिंग निर्मलशोभितिंग जन्म लिंगम, लिंगम जन्मा तत् प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं सदा सदाशिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्द ितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेशितशोभितलिङ्गं दक्षसुयज्ञविनाशनकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सुशोभितलिङ्गं पापविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्ग लिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरु सुरभरपूजितलिङ्गं सुरवनपुष्प सदाशितलिङ्गं परमपदं परमात्मकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गं बिल्भाषकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिसाकैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैस्तुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् आघोरपापसंहारम् एकबिल्वं शिवार्पणं सालग्रामेषु विप्रेषु तटाके योः यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पणं दन्तिकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं सिवार्पणम् एक एकं च बिल्वपत्रं च कोटियज्ञफलं लभेत् महादेवस्य पूजार्धम् एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं गयाप्रयागदृश्या च एकबिल्वं सि शिवापण उमया सह देंश वाहन नंदीशंकर मुच्यते सर्वेभ्यो एक शिवा ओं नम शिवाय